सो तर्हि किरण్ भवती प्रथमं श्लोकं वदति वा? पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्, उत्तमं। राघवेन्द्र, द्वितीयं श्लोकं संस्कृतस्य प्रसाराय। संस्कृतस्य प्रसाराय नैजं सर्ववदाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। तत्र द्वितीयपादः संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। ददामि अहं। ददाम्य ददाम्यहं। ददाम्यहम् सो पुनः वदतु। हा संस्कृतस्य प्रसाराय नैजं सर्वददाम्यहम् सर्वं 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 नैजं ददाम्यहम् सर्वं ददाम्यहं। नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। उत्तमं, सम्यक्। तर्हि तृतीय श्लोकं तत्र ऋचा भगिनी। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सम्यक्। शिवमहोदय, चतुर्थं श्लोकं हिन्दुधर्मं समाजं च। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तदा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। सम्यक्। तत्र तथा इति भवति, अस्तु वा? सत्यं। तत्र कदाचित् प्रादेशिक भाषायाः प्रभावेण तकारस्य स्थाने दकारः इत्यादिकं भवति, परन्तु तथा इति। अस्तु, सम्यक्, उत्तमं। तर्हि तत्र गीतं पूर्वं अहम् उक्तवान् आसम्। तत्र कः गायति? सुरससुबोधा गीतं। तत्र एवं कुर्वन्तु। प्रिया भगिनी, जय गणेशः, राम, राघवन्, अस्तु। एवं कुर्मः। तत्र अस्तु, मीरा भगिनी जय गणेशः, अनन्तरं राम, प्रिया भगिनी चत्वारः, अनन्तरं मैत्रेयी। अस्तु। भवन्तः पञ्चजनाः अद्य कुर्वन्तु, अनन्तरं वयम् अग्रे के इति वदामः, अस्तु वा? तत्र एवं भवति। तत्र जय गणेश भवान् तत्र आरम्भिक पङ्क्तयः सन्ति किल, सुरससुबोध, ताः पङ्क्तीः भवान् गायतु, अस्तु वा? वीणा भगिनी कविकोकिल, ताः पङ्क्तीः भवती गायतु। अनन्तरं तत्र अन्ये राम महोदय, अनन्तर महाभारत व्यासविरचित गणेशलिखित तद्। अनन्तरं तत्र मैत्रेयी भवती तत्र कुरुक्षेत्रसमराङ्गणगीता। अनन्तरम् अन्य कः? प्रिया भगिनी। प्रिया भगिनी भवती अन्तिम तत्र कविकुलगुरु नव रसोन्मेषज तद्। अनन्तरं जय गणेश भवान् तत्र रौण्ड् अप् करोतु, सुरससुबोध पुनः एकवारम्, अस्तु? अस्तु। तर्हि एकक्षणम् अहम् अत्र भवतः सर्वान् अत्र योजयामि। तत्र तेन अनन्तरं कः कृपया तत्र किं भवति, यदा एतादृश एतत् करोमि किञ्चित् कष्टम् अनुभवामि, तदर्थमेव मीरा भगिन्याः अनन्तरं कः? राम किल? राम किमपि वदतु। राम अस्तु अस्तु, यदा भवान् वदति तदा भवतः चित्रम् आगच्छति, सुलभं भवति। अनन्तरं मैत्रेयी, मैत्रेयी अत्रैव अस्ति, चिन्ता नास्ति। अनन्तरं मैत्रेयी अनन्तरं का? प्रिया किल? प्रिया किल? प्रिया। अस्तु, सम्यक्। सर्वे आगतवन्तः किल? पञ्चजनाः अपि, सम्यक्, उत्तमं।
हाँ जय गणेश। सुरससुबोधा विश्वमनोज्ञ ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा कौरव पांडव संगरमतिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। कुरुक्षेत्र समरांगण गीता विश्ववंदिता भगवद्गीता अमृत मधुरा कर्म दीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। कविकुल गुरु नवरस सोन्मेषज ऋतुरघुकुमार कविता विक्रम शाकुन्तल मालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। सुरससुबोधा विश्वमनोज्ञ ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। कवि उत्तमम्। कोकिल भगिनी पर्याप्तं कवि कोकिल भगिनी पर्याप्तं पर्याप्तम् एकवारमेव। अस्तु सम्यक् उत्तमम्। सो तर्हि सम्यक् गीतवन्तः। एवमेव अग्रे अग्रिम आगामि सप्ताहे कः के गायन्ति नूतनाः के गायन्ति ऋचा भगिनी राघवेन्द्रः नवनीता कृपया लिखति वा के इति। ऋचा राघवेन्द्रः अनन्तरम् आशीषः वीणा श्यामः पञ्चजनाः अभवन् वा। अस्तु सम्यक् भवन्तः पञ्चजनाः अग्रिमसप्ताहे गायन्तु। तत्र मैत्रेयी अनन्तरं तत्पूर्वम् एकवारं हरिप्रिया गीतवती सः रागः भवतु अस्तु वा। हरिप्रिया यथा गीतवती पूर्वम् एकवारम् अनन्तरम् इदानीं मैत्रेयी यथा गीतवती सः रागः भवतु अस्तु वा। सो तत्र जस्ट् टु गिव् एन् ऐडिया तत्र हरिप्रिया भवती गातुं शक्नोति वा यथा भवती पूर्वं गीतवती तत्र मैत्रेयी भवती अपि गातुं शक्नोति वा। तर्हि आरम्भिकपङ्क्तिः हरिप्रिया अनन्तरं भवती कुत्र अस्ति मैत्रेयी किमपि वदतु मैत्रेयी। नमस्ते। नमस्ते अस्तु सम्यक् उत्तमम् एकक्षणं। सो एवं कुर्मः तत्र मैत्रेयी भवती केवलं सुरसु सुबोध तत् भवती गायतु हरिप्रिया सा गायति भवती अनुगायतु लैन् बाय लैन् इत्युक्ते सुरस सुबोध विश्वमनोज्ञा इति तत्र लैन् तत् पूर्णं मैत्रेयी गायति अनन्तरं हरिप्रिया भवती अनुगायतु तथा लीड् एण्ड् फालो केवलम् आरम्भिकपङ्क्तिः एव सम्पूर्णगीतं मास्तु अस्तु वा। मैत्रेयी आरम्भं करोतु। सुरससुबोधा विश्वमनोज्ञा सुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना।
नैव क्लिष्टा न च कठिना। सम्यक्, उत्तमम्। सो एवं प्रायः एषः रागः एतस्मै एतत् गीतमस्ति सम्यक् भवति। एतेन एव रागेण वयं गायामः, अस्तु वा? भवन्तः पञ्चजनाः अपि एवं प्रयत्नं कुर्वन्तु। अस्तु, तर्हि अग्रे सरामः। तत्र गृहपाठरूपेण अहं सूचितवान् आसम् एतान् अंशान् भवन्तः अस्मिन् सप्ताहे कुर्वन्तु इति। प्रथमं सर्वे मम वाट्साप् सन्देशं पठितवन्तः वा? न पठितवान्? भवान् किमपि प्रेषयति, कः पठति? भवान् तु अधिकं प्रेषयति, अहं किमपि न पश्यामि, किमपि न पठामि। तथा कोऽपि अस्ति वा अत्र? नास्ति। सर्वे भवन्तः राघवेन्द्र किम्? Traveling. I was traveling to India, so could not read through everything. पश्यन्ति वा, पठन्ति वा, अवगच्छन्ति वा? श्रूयते वा मम ध्वनिः इदानीं? हा, तत्र किमपि भवतु, परन्तु अस्मिन् समूहे, इत्युक्ते अस्माकं प्राथमिकवर्गस्य वाट्साप् समूहः अस्ति किल, तत्र अन्ये यत् प्रेषयन्ति पठन्ति वा न वा सः भिन्नविषयः। अहं यत् प्रेषयामि, नवनीतः यत् प्रेषयति, मोहन महोदय कदाचित् प्रेषयति, तान् सन्देशान् भवन्तः पठन्तु एव, अस्तु वा? It is required that being part of this class and being part of the WhatsApp group, you are required to see the messages that we send, read and understand. If you don't understand, let us know. That is required for this class. Otherwise, अनन्तरं भवन्तः अग्रे न गच्छन्ति। अस्तु, तर्हि गतसप्ताहे वर्गस्य अनन्तरम् अहं प्रेषितवान्, वर्गात् अनन्तरम् एवं गृहपाठः इति होम्वर्क् रूपेण, अस्तु वा? अनन्तरं तत्र प्रश्नः आगतः। केचन उक्तवन्तः, ओ अहं देवनागरी लिपिं न जानामि, भवन्तु देवनागर्या एव प्रेषयति। अस्मिन् सप्ताहे अहं देवनागरी लिप्याम् अपि प्रेषितवान्, रोमन् स्क्रिप्ट् लिप्याम् अपि प्रेषितवान्। सो तत्र तद् एक्स्क्यूस् न भवतु इति, अस्तु वा? सो तर्हि राघवेन्द्रः वदति सः तु ट्रावेल् कुर्वन् आसीत् इति। इतः परम् अस्मिन् समये भवतु, ट्रावेल् करोमि, ओ गतसप्ताहे वर्गं न आगतवान्, वाट्साप् न दृष्टवान्, नो एक्स्क्यूजस्। तत् सर्वं डाग् एट् मै होम्वर्क् इति भवति, अस्तु वा? तथा मास्तु। सो भवन्तः वर्गम् आगच्छन्ति न आगच्छन्ति, अथवा वीडियो पश्यन्ति न पश्यन्ति, तद् नास्ति। इत्युक्ते कारणं किमपि भवतु, परन्तु भवन्तः गृहपाठरूपेण असैन्मेण्ट् इति वदामः किल, तद् भवन्तः कुर्वन्तु एव। तदा एव भवन्तः किञ्चित् अग्रे गच्छन्ति, नो चेत् कुत्रापि न गच्छन्ति भवन्तः, एकत्र एव भवन्ति संस्कृतविषये। अस्तु वा? अस्तु, तत्र प्रथमः अंशः आसीत् अभ्यासपुस्तके एतान् पुटान् पठन्तु इति। पुटः इत्युक्ते पुटः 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 इति। एतान् पुटान् पठन्तु इति। पेज् 1 to 15 and page 18 पठितवन्तः वा? के न पठितवन्तः? I could not, Raghavendra already has said an excuse, that's okay. Besides him, who else could not read pages 1 to 15 and page 18? Astu, Umeshah ekah uttamam. Anya kopi asti va? Tatra etadasti. Astu, samek. Tarhi tatra kopi prashnah asti va? Pages 1 to 15, page 18. अथ केवलं पठनं तावदेव। यदा पठन्तु इति वदामः तत्र प्रश्नः अस्ति वा भवताम्? Any questions related to page 1 to 15 and page 18?
I have one question. अस्तु, कः प्रश्नः? For page number 4, 1.2 U, it's saying yuvatihi. सत्यं. हाँ, तत्र किमस्ति? पदद्वयम् अस्ति. युवतिः इति अपि शुद्धं, युवती इत्यपि शुद्धं, युवती इति. सो वयं तत्र युवतिः इति अस्ति, किञ्चित् भिन्नप्रकारेण तत् पदमस्ति. अत्र तु वयं युवती इति वदामः, चिन्ता नास्ति. अस्तु वा? सा युवती इति चिन्ता. हरिप्रिया आत्रेय प्रश्नः? In 1.9 Mathura Raja Ugrasena. Is it Mathura Yaha? अस्तु. सो इत्युक्ते अत्र किमस्ति? 1.9 तत्र तु रामायणस्य कथा, रामस्य कथा. 1.9 तत्र कृष्णस्य कथा, महाभारतस्य. अत्र किमस्ति? आवरणम् इति वदामः. आवरणम्. आवरणे किमपि पदमस्ति. तस्य क्षमतां तस्य पदस्य तत्र यथा वयं पठितवन्तः, सः रामः, रामस्य पत्नी सीता. सो रामः इति एकं पदं, रामस्य इति भिन्नं पदं. तत्र सः रामः अथवा तस्य नाम रामः, तत् एकं पदं. रामः अस्ति, रामस्य पत्नी सीता, रामस्य इति भिन्नं पदं भवति. तथैव सीता, सीतायाः, सा सीता, सीतायाः पतिः रामः अथवा सीतायाः पुत्रः लवः. तो सीता इति एकं पदं, सीतायाः इति भिन्नं पदम्. अस्तु वा? उदाहरणं हरिप्रिया. हरिप्रिया संस्कृत छात्रा, संस्कृतं पठति इति. हरिप्रियायाः पुत्रः आत्रेयः. अस्तु वा? हरिप्रिया, हरिप्रियायाः इति पदद्वयं. तथैव जानकी, जानक्याः. अनन्तरं वाहनं, वाहनस्य अथवा मित्रं, मित्रस्य इति. अत्र 1.9 अनन्तरं 1.9 इत्यत्र किं करणीयमस्ति? आवरणे यत् पदमस्ति तस्य पदस्य यथा रामः, रामस्य, सीता, सीतायाः, जानकी, जानक्याः, मित्रं, मित्रस्य, तथा परिवर्तनं कृत्वा तद् पदं लिखन्तु इति अस्ति. सो मथुरा इति अस्ति. भवती वदतु हरिप्रिया. हरिप्रिया मधुरस्य. सत्यं. मीना भगिनी, अन्ये मा वदन्तु, वक्तुम् इच्छन्ति वदन्तु, म्यूट् मध्ये वदन्तु. अस्तु वा? यदा अहं कमपि पृच्छामि सः एव वदतु. भवन्तः अपि वदन्तु, उत्तमं, परन्तु म्यूट् मध्ये भूत्वा वदन्तु. हरिप्रिया पुनः वदतु. मथुरा, मथुरायाः. मथुरायाः राजा उग्रसेनः. भवती उदाहरणम् आवरणे यदस्ति तदेव लिखामः. तत्र किं भवति? यदि आङ्ग्लभाषायां वदामश्चेत् मथुरा द किङ्ग् उग्रसेन, इट्स् नाट् रैट्. किं वदामः? मथुरायाः राजा उग्रसेनः इति सम्यक् भवति. अस्तु वा? अवगतं? तथैव अन्यपरिवर्तनानि अपि. किరణ్ भगिनी. For page 14, Astu. Exercise 2.3. Astu. So it says here, etat chitram pashyatu chitrasya adharena. What does that mean? आधारेण, आधारः. उदाहरणम् अत्र दूरवाणी अस्ति, मम हस्तः अस्ति. दूरवाण्याः आधारः हस्तः, हस्तः आधारः इति. तथैव अत्र कानिचन पदानि सन्ति. पदानि कानि? तत्र एकक्षणं पुनः तत्र गच्छामि. कुत्र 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 2.3 तत्र चित्रस्य आधारेण चित्रमस्ति. चित्रं पश्यतु. चित्रं यथा चित्रं, चित्र किं किम् अस्ति? तद्
अवलम्ब्य तदुपयुज्य तद् आधारेण इति अर्थः। इत्युक्ते उदाहरणमत्र किमस्ति, एकः आपणिकः, आपणिकः इत्युक्ते विक्रेता, विक्रेता इत्युक्ते सेलर्, प्रायः आपणः सेलर् अस्ति अत्र। अनन्तरं दम्पती, तत्र पतिः पत्नी आगतवन्तौ, तत्र एतद् आधारेण इत्युक्ते चित्रं दृष्ट्वा वाक्यानि लिखन्तु इति, तावदेव। अस्तु, अवगतम्? No, I didn't get any of that. अस्तु, चित्रमस्ति, चित्रं पश्यतु, चित्रं पश्यतु। Yeah, see the picture. अनन्तरं वाक्यं लिखतु, वाक्यम् अथवा सम्भाषणं लिखतु, रैट् सेण्टेन्सेस् इति, तत्र तावदेव। Okay, so I did write some sentences, but I didn't understand the question, what that meant. Chitrasya adharena. So, adharena based on that iti arthah. Oh, based on that. Okay. Okay, thank you. All right. Astu. Umesha. 1.6, I'm trying to learn the directional. So, atra asti, tatra asti, kutra asti meaning farther, much farther, right? No. Kutra asti iti prashnah. प्रश्नः उदाहरणं संस्कृतवर्गः अत्र अस्ति। उमेश, संस्कृतवर्गः कुत्र अस्ति? अस्तु, अमेरिकादेशः अत्र अस्ति, अमेरिकादेशः अत्र अस्ति। भवान् अमेरिकादेशे अस्ति किल? अत्र अस्ति। न उमेश, भवान् अमेरिकादेशे अस्ति अथवा कनाडा देशे अस्ति? कुत्र अस्ति भवान्? अमेरिका अस्ति। अमेरिकादेशे अस्ति। हाँ, सो अमेरिकादेशः अत्र अस्ति। अमेरिकादेशः कुत्र अस्ति उमेश? अमेरिकादेशः अत्र अस्ति। अमेरिकादेशः अत्र अस्ति। ओके। भारतम् अन्यत्र, भारतम् अन्यत्र अस्ति। हाँ, उमेश, भारतं कुत्र अस्ति? भारत अन्यत्र अस्ति। अन्यत्र अस्ति। देवः सर्वत्र अस्ति। देवः सर्वत्र अस्ति। उमेश, देवः कुत्र अस्ति? देवः सर्वत्र अस्ति। सर्वत्र अस्ति। अस्तु, उत्तमम्। उमेश, अमूल्यमहोदयं पृच्छतु। अमूल्यमहोदयं पृच्छतु, गोविन्दः कुत्र अस्ति? पृच्छतु। अमूल्यमहोदय, गोविन्दः कुत्र अस्ति? गोविन्दः कुत्र अस्ति? गोविन्दः कुत्र अस्ति? गोविन्दः तत् अन्यत्र अस्ति। अन्यत्र अस्ति। इत्युक्ते अहं कैलिफोर्निया मध्ये अस्मि, महोदयः सिन्सिनाटि मध्ये अस्ति, अन्यत्र अस्ति। अस्तु वा? सो कुत्र इति प्रश्नः। अत्र इति उत्तरम्, अत्र इति उत्तरम्, अत्र इति उत्तरम्, अन्यत्र इति उत्तरं, सर्वत्र इति उत्तरं, कुत्र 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 प्रश्नः। अस्तु वा? एकत्र चिन्ता मास्तु। इदानीं तु तद् अन्यत् पुनः पठामः, अनन्तरं पठामः। अस्तु वा? तत्र एवमस्ति। उदाहरणं पुस्तकं, दूरवाणी, उपनेत्रं, घटी, एकत्र। पुस्तकं, दूरवाणी, उपनेत्रं, घटी, एकत्र। अस्तु वा? एकत्र। You don't follow it up with asti? मास्तु, इदानीं मास्तु, अनन्तरं पठामः। तदर्थमेव अनन्तरं पठामः इति उक्तं, वदामि अनन्तरं। वीणा भगिनी। 1.9b actually, the second line actually I got confused. क्षम्यतां, तत्र एकत्र तत्र अस्ति सन्ति, किमर्थं न वदामः? अनन्तरं पठामः। अधुना तु अण्डर्स्टुड्। अस्तु वा? केवलं वस्तूनि वदामः। यथा घटी, दूरवाणी, उपनेत्रं, पुस्तकम्, एकत्र, तत्पर्याप्तम्। अस्तु वा? वीणा भगिनी।
1.9b, actually, I have one doubt. In the second 1.9b. 1.9, in that, the second part, Saha Arjunaha Krishnasya Bhagini Subhadrayaha Pati or Bhaginyaha Subhadrayaha Pati. What should it come there? Bhavati vadatu. Kim avashakam? Saha Arjunaha Krishnasya Bhaginyaha Subhadrayaha Pati. Wow, Bhavati 100% praptavati. Uttamam. Thank you. So I got a little confused. Thank you. Samyak. Yatha aham Haripriya muktavaan Mathura Rajaha Ugrasena iti vadamah ashuddham. Kimartham? Mathura, the king Raja kimapi bhavati. Tatheva atrapi Krishnasya Bhagini Subhadra iti Krishnasya Bhagini Subhadra सम्यक् एव परन्तु तत्र प्रश्नः तथा नास्ति अर्जुनः कः इति अस्ति अर्जुनः सुभद्रायाः पतिः सुभद्रा का भगिनी अस्ति कस्य भगिनी अस्ति कृष्णस्य भगिनी तर्हि कृष्णस्य भगिन्याः इदानीं सुभद्रा अस्ति किल भगिनी सुभद्रा इति अस्ति सुभद्रायाः पतिः अर्जुनः इति वदामः यथा सुभद्रायाः because Bhagini not independent इदानीं dependent अस्ति सुभद्रा तो यथा सुभद्रायाः भगिन्याः इति अपि तत्र भवति अस्तु वा I confused. Thank you. सम्यक् उत्तमम् अन्य कोऽपि प्रश्नः कस्यापि नास्ति सो एवं भवन्तः तत्र पठन्तु गृहपाठं कुर्वन्तु प्रश्नाः सन्ति चेत् तत्र आगत्य पृच्छन्तु अस्तु वा तथा कुर्वन्ति तदा एव भवन्तः अग्रे गच्छन्ति संस्कृतविषये तर्हि द्वितीय अंशः आसीत् एषः अंशः तु आङ्ग्लभाषया एव अस्ति तत्र 36 क्रियापदानि सन्ति 36 वर्ब्स् सन्ति अनन्तरं तत्र पेज् 5 and 6 अथवा 7 and 8 देवनागरीं जानति चेत् पेज् 5 and 6 of the 12-page handout अथवा पेज् 7 and 8 of the 12-page handout ततः क्रियापदानि इत्युक्ते कालम् 1 पठति क्रीडति भवति अस्ति तत् स्वीकृत्य अनन्तरं तत्र 12 पदानि सन्ति किल सः सा तत् एषः एषा एतत् अनन्तरं भवान् भवति सो तत्र 8 अभवत् रामः सीता जानकी मित्रं 12 तत्र 12 पदानि तानि पदानि स्वीकृत्य किं करणीयं सः पठति सः पठति एकं वाक्यम् अभवत् सा पठति अभवत् तथा 12 तत्र नामपदानि सर्वनामपदानि इति वदामः नौन्स् इति तत्र अनन्तरं 36 क्रियापदानि वर्ब्स् सन्ति 1 to 1 करणीयं 12 times 36 अहम् उक्तवान् तत्र 436 सेण्टेन्सेस् भवन्तः वक्तुं शक्नुवन्ति कृतवन्तः वा कोऽपि गतसप्ताहे अपि उक्तवान् आसम् तत्र केचन कृतवन्तः केचन न कृतवन्तः were you able to do 436 sentences that is repetitive but it इदानीं तु भवन्तः AI क्षेत्रे तु भवन्तः जानन्ति किं तद् किमपि वदन्ति किल रीजनरेटिव् जनरेटिव् किमपि वदन्ति तत्र तथा तत्तु AI अस्ति अस्माकं तु NI अस्ति नेचुरल् इंटेलिजेंस NI यदि वर्धतामिति चिन्तयामः एवं करणीयम् so we have to do this to improve our NI कृतवन्तः वा न वा आम् न Can you repeat one thing? Actually, when I'm practicing, I got aham, saha, sa, tat, aham nasti itra. Aham, there's no aham here. Only saha, saha. Saha, sa, tat. Tat. Astu va? Eshaha, esha, etat. Etat. Bhavan, bhavati. Astu va? Antam, Ramaha, Sita, Janaki, Mitram. 3 plus 3 plus 2 plus 4 12 अवगतम् आम्
I have done for all. I have Actually, done for all. I missed the mitram. I think that's why my count is wrong. Mitram vahanam. Vahanam. I didn't use vahanam. Vahanam patati. Then suddenly you get a doubt. How can vahanam patati? So tadartham mitram iti uktavana. Astu va? Meera bhagini kim? I have done all for patati. I mean, like ti. I have done for all the 12. And aham patami. No. That's right now it's 6:36 in California. You're talking about 6:38. Hold on. So right now only ti. So I have done for all uttamam. Meera bhagini krutavati uttamam. 436 uttamam. So look at her. That's how we also should do. 436 sentences. Uttamam. Anybody who here was done 436? Oh, uttamam. Shrikant Mahodaya, Amulya Mahodaya. Uttamam. Where is Atreya? What happened? You didn't do? Come on, you should be doing it very fast, right? All you have to do is just put, you know how to do this one? Very simple. Bhavanta kim kurvanto, bhavatam gruhe na janami. In some houses, they may have something on the, little white board or something. Tatra likhanto. Then you keep your 12-page handout here. Look at that. Saha patati. Sa patati. That's it. Athava, look at the Kriyapada Koshtakam patati. Put all the 12 there. Saha patati. Saha patati. Sa patati. Tat patati. Yeshah patati. Yesha patati. Etat patati. Bhavan patati. Bhavati patati. Ramah patati. Sita patati. Janaki patati. Mitram patati. Avagatam. It took probably less than a minute. So 36 minutes. So for Haripriya Bhagini, you can do it like a game with him and see who will win. And I'm not asking to do every day. At least once a week. Just once. Astu. Agre Ksharamaha. Tatra idanim Meera Bhagini uktavati tatheva parantu aham iti tatra bhavatu iti. Parantu tatra tu gacchati patati iti na bhavati. Pathami iti bhavati. Astu va? So tadeva. Tatra tu kevalam 36 sentences eva. Kimartam? Aham iti ekameva padam. Aham pathami. Aham kridami. Aham bhavami. Aham asmi. Aham likhami. Tatha. Astu va? Kopi krutavan? Anybody who has done with me? Yes, I did everything with me. Aham. Astu. Samyak. Priya Bhagini krutavati. Jai Ganesha krutavan. Uttamam. Jai Ganesha krutavan. Maitreyena krutavati va? Astu. Samyak. Uttamam. In the 12-page handout, we have 41 words. If we minus 2, we have almost 39 words to do. Samyak. Anantaram tatra. Two questions. So there are two words which I think I want your help in. Grahanati is that? Grunhati. Grunhati. Satyam. Grunhati. Tatra udaharanam Amule Mahadaya. Aham Duravanim Kshipami. Grunhatu. Gruhitavan. Astava. Grunhati. Navanita. Aham etam gathim kshipami. Astava. Grunhatu. Grunhati va? Gruhitavan. Kshipati. Grunhati. Tatra, bhavantah yada cricket match pashyanti, catch. Grunhati. I think last one, avahyati. Ahvayati. Udaharanam. Amulya Mahodaya, Shvaha अस्माकं संस्कृत भारती कार्यालय अस्ति किल महोदय तत्र सत्यनारायण कथा तद् आधारीकृत्य
एकं चलनचित्रं वयं रचितवन्तः, तस्य चलचित्रस्य लोकार्पणकार्यक्रमः भवति, रिलीस् फङ्क्षन् भवति। कृपया आगच्छतु, अहम् आह्वयामि, अहं भवन्तम् आह्वयामि, अमूल्यमहोदय कृपया आगच्छतु, आह्वयति, अस्तु वा? गोविन्दः अमूल्यमहोदयम् आह्वयति, आह्वयति, गोविन्दः आह्वयति। अवगतम्? काका आह्वयते काकान्? तत्रापि तत्र किञ्चित् भेदः अस्ति, तत्र न गच्छामः, परन्तु समानं, सत्यम्, आह्वयते, सत्यं सत्यम्। अन्य कोऽपि प्रश्नः? महोदय एक प्रश्न एक्चुअली इन संस्कृतम् एकः प्रश्नः अस्ति how do we pronounce palam or phalam, which is the right फलं, फलं, phalam, okay. फलं, तत्र संस्कृत किं भवति, अल्पप्राणः महाप्राणः इति वदामः। तत्र बहु सुलभम्। अत्र हस्तः अस्ति किल, हस्तम् एवं स्थापयन्तु, अत्र एवं, तत्र एतावत् तत्र भवतु मुखात्। अनन्तरं यदा भवती क इति वदति, तत्र श्वासः बहिः न आगच्छति। क ख ख इति वदामः, श्वासः गच्छति, अत्र स्पर्शं करोति। क ख ग घ च छ ज झ त थ द ढ न त थ द ध न प प फ ब भ म। तथा यदा यदा अल्पप्राणः भवति, श्वासः अत्र श्वासस्य स्पर्शः न भवति। महाप्राणः भवति, श्वासः तत्र गच्छति, स्पर्शति, अस्तु वा? धन्यवादः। अस्तु, अन्य कोऽपि प्रश्नः? तर्हि वयम् अग्रे सरामः। सो तत्र ति अभवत्, मी अभवत्, तथैव गतसप्ताहे वयं तु प्रयोगमपि कृतवन्तः। तत्र किम् उक्तवन्तः वयं, तत्र केवलं बालकः इति एकं पदं भवतु, बालकः क्रीडतु, बालकः पठतु, तथा वाक्यानि कुर्वन्तु। परन्तु तत्र अहम् उक्तवान् आसम्, भवतु अस्तु तद्विहाय अन्यानि पदानि। किमर्थम् इत्युक्ते भवतु अस्तु कदाचित् भ्रमः भवति, बालकः भवतु इत्युक्ते किं, तत्र बालकः अस्तु इत्युक्ते किम् इति। तदर्थमेव क्रियापदद्वयं त्यजामः, अन्यानि क्रियापदानि पठति आरभ्य पठतु, तत्र द्वितीयकालं, सेकेण्ड् कालम्, अस्तु वा? न कृतवन्तः कृपया अस्मिन् सप्ताहे कुर्वन्तु, अस्तु वा? If you are not able to do any of A, B, C, D, E, पञ्चांशाः तत्र सन्ति, अस्मिन् सप्ताहे कुर्वन्तु, अस्तु वा? वयम् अग्रे सरामः। इदानीं समयः पादोनसप्तवादनं, समयः पादोनसप्तवादनं, पादोनसप्तवादनं। समयविषये अभवत् किल, वयं पूर्वं पठितवन्तः किल, 1 2 अभवत् समयः, सत्यम्। अस्तु, समयः अधुना, इदानीं समयः पादोनसप्तवादनं। राघवन् महोदय, भवान् यत्र अस्ति, समयः कः? राघवन् जी, अनम्यूट। या, अनम्यूट, सॉरी। पादोनदशवादनं। समयः पादोनदशवादनं। राघवन् ऋचा, समयः कः? ऋचा, समयः कः? समयः पादोनसप्तवादनं। सम्यक्। ऋचा, आशीष, समयः कः? आशीष, दशवादनं। दशवादनं, सॉरी, दशवादनं। आशीष, देविका। देविका भगिनी, समयः किं? समयः कः? कः?
समयः कः? समयः पादोनदशवादनम्। सम्यक्। देविका, किरण। किरण भगिनी, समयः कः? समयः पादोनदशवादनम्। सम्यक्। किरण, आत्रेय। आत्रेय, समयः कः? समयः पादोनसप्तवादनम्। हा, उत्तमम्। पादोन इति तथा भवति, अस्तु वा? समयः 5 अधिक दशवादनम्। समयः 5 अधिक दशवादनम्। समयः 5 अधिक दशवादनम्। 5 अधिक। समयः 10 अधिक दशवादनम्। 10 अधिक दशवादनम्। समयः 10 अधिक दशवादनम्। समयः 5 ऊन दशवादनम्। 5 ऊन दशवादनम्। समयः 10 ऊन दशवादनम्। 10 ऊन दशवादनम्। 10 ऊन दशवादनम्। 5 ऊन दशवादनम्। दशवादनम्। 5 अधिक दशवादनम्। 10 अधिक क्षम्यतां, दशवादनम्। हाँ, समयः कः? सपाददशवादनम्। हाँ, सपाददशवादनम्। समयः 20 अधिक दशवादनम्। 20 अधिक दशवादनम्। समयः 25 अधिक 25 अधिक दशवादनम्। समयः 35 अधिक दशवादनम्। समयः 40 अधिक दशवादनम् अथवा 20 ऊन एकादशवादनम्। 20 ऊन एकादशवादनम्। 5 अधिक 5 ऊन 10 अधिक 10 ऊन 20 अधिक 20 ऊन 20 ऊन। अस्तु वा? समयः। अधुना कैलिफोर्निया मध्ये 10 ऊन सप्तवादनम्। समयः 10 ऊन सप्तवादनम्। प्रिया भगिनी, समयः कः? You're asking me my time now? भवती यत्र अस्ति तत्र। समयः अस्तु। हरिप्रिया, समयः कः? समयः 10 ऊन। 10 ऊन। समयः 10 ऊन सप्तवादनम्। भवती कैलिफोर्निया मध्ये अस्ति वा? अस्तु, सम्यक्। हरिप्रिया, ऋतु। ऋतु भगिनी, समयः कः? समयः 10 ऊन दशवादनम्। सम्यक्। ऋतु, प्रिया। प्रिया भगिनी, समय कः? समयः how do I say 8:50? तदेव भगिनी, नववादनं। 10 ऊन नववादनं। न, नववादनं। पुनः तत्र ऋचा वा का पृच्छतु? पूर्वं का पृष्टवती? अस्तु, अहमपि स्मृतवान् नाम। ऋतु। ऋतु and प्रिया, पुनः समयः कः? प्रिया भगिनी, समय कः? समयः 10 ऊन नववादनम्। प्रिया, अमूल्य। अमूल्य महोदय, समयः कः? समयः 10 न्यून 11वादनम्। 11वादनं? न, 10वादनं। 10वादनं। अमूल्य महोदय, प्रश्नः कः?
दश न्यून दश ऊन द्वयमपि सम्यक् एव न्यून अथवा ऊन द्वयमपि सम्यक् धन्यवादः अस्मिन् सप्ताहे अभ्यासं कुर्मः अस्तु वा उदाहरणम् इदानीं कैलिफोर्निया मध्ये नव ऊन सप्तवादनं न्यूयार्क सिटी नव ऊन दशवादनं शिकागो नव ऊन नववादनं डेन्वर् नगरं नव ऊन अष्टवादनम् अस्तु वा अलास्का मध्ये नव ऊन किं पञ्चवादनं सम्यक् हवाई चतुर्वादनं पञ्च ऊन चतुर्वादनं सम्यक् उत्तमं पुनः अग्रे सरामः बालकः बालकाः शिक्षकाः अध्यापकः अध्यापकाः सैनिकः सचिवः सचिवाः वैद्यः वैद्याः चषकः चमसः वृक्षः ग्रामः देशः देशाः तथैव बालिका बालकः बालकाः बालिका बालिकाः बालिका बालिकाः बालिका बालिकाः महिलाः सेविका शिक्षिका अध्यापिका सचिवाः निर्मला सीतारामन सचिवाः महिला पीठिकायाः नास्ति उत्पीठिकाः केवलम् उत्पीठिका अस्ति किल तत्र विसर्गं योजयन्तु तावदेव यथा बालिकाः तावदेव बालिका विसर्गं योजयामः बालिकाः महिला विसर्गः महिलाः तावदेव या इति नास्ति पुनः उत्पीठिकाः वार्तापत्रिका पाञ्चालिकाः कुञ्चिकाः तालः कुञ्चिका तालः कुञ्चिका तालाः कुञ्चिकाः क्षम्यताम् लेखन्यः घट्यः दूरवाण्यः तत्र पदद्वयमस्ति दूरवाण्यः दूरवाण्यः
दूरवाणी अस्ति दूरवाण्याः ब्रांड सैमसंग तद् भिन्नं पदं दूरवाण्याः भिन्नं पदं वा दूरवाणी दूरवाण्यः दूरवाणी दूरवाण्यः दर्वी दर्व्यः पुष्पाधानी पुष्पाधान्यः अंकनी अंकन्यः मार्जनी मार्जन्यः सम्मार्जनी वाहनं वाहनानि द्वाराणि गृहं पुस्तकं पुस्तकानि पुष्पं पुष्पाणि फलं फलानि नगरं मंदिरं मंदिराणि अर्चकः भक्ता मीराबाई कृष्णस्य भक्ता भक्तः आंजनेयः रामस्य भक्तः भक्ताः कौस्तुभ प्रश्नः कः न और न तो जित न और न भक्तानि और भक्तानि न तत्र भक्तानि नास्ति तत्र भक्तः भक्ताः पुस्तकं पुस्तकानि तत्र पुस्तकानि और पुस्तकानि एकक्षणं what comes out of your mouth now or now whatever that comes out of your mouth that is correct idanim astu va whatever that comes from your mouth it's correct astu va तथा चिन्तयामः अनन्तरं इदानीं April 22nd 2024 प्रायः April 22nd 2027 we will come to understand why अस्तु वा तावत् पर्यन्तं whatever that's coming from our mouth that's correct अस्तु अग्रे सरामः सः बालकः ते बालकाः आत्रेयः बालकः कौस्तुभः बालकः अमूल्यः बालकः जयगणेशः बालकः बालकाः सः बालकः ते बालकाः सः बालकः ते बालकाः सः शिक्षकः ते शिक्षकाः सः सचिवः ते सचिवाः सः वृक्षः ते वृक्षाः सः ग्रामः ते ग्रामाः सः देशः ते देशाः सः आसन्दः ते आसन्दाः सः चषकः ते चषकाः सः चमसः ते चमसाः सः स्यूतः ते स्यूताः सः घटः ते घटाः अस्तु किरण बालिका हरिप्रिया बालिका देविका बालिका वीणा बालिका मीरा बालिका बालिकाः सा बालिका ताः बालिकाः
सा महिला महिलाः सा सचिवा निर्मला सीतारामन सुषमा स्वराज पूर्वं अनन्तरं स्मृति ईरानी सचिवा सा सचिवा सा चालिका चालिकाः वाहन चालिकाः सा क्षम्यतां सा शिक्षिका अध्यापिका अध्यापिकाः सा उत्पीठिका सा वार्तापत्रिका सा पांचालिका सा कुंचिका ताः कुंचिकाः सा नर्तकी ताः नर्तक्यः सा चित्रकारी चित्रकार्यः दूरवाणी सा दूरवाणी दूरवाण्यः सा लेखनी लेखन्यः सा अंकनी ताः अंकन्यः वाहनं वाहनानि तत् वाहनं तानि वाहनानि पुनः यथा कौस्तुभमहोदय पृष्टवान् नकारः नकारः चिन्ता मास्तु यत् भवन्तः उच्चारयन्ति तदेव सम्यक् परन्तु बहु चिन्तनं कृत्वा मा वदन्तु तदा अशुद्धं भवति it should just come out the way it comes out is correct अस्तु वा बहु चिन्तनं कृत्वा कुर्वन्ति तदा दोषः भवति अस्तु वा संस्कृतम् एकरीत्या स्वाभाविकतया स्वाभाविकी भाषा इति वदामः इत्युक्ते नेचुरल लैंग्वेज इव तत्र सर्वाः भाषाः नेचुरल एव भवन्ति किं वदामि यत् वयं वदामः तद् शुद्धमित्येव चिन्तयामः अधुना अस्तु वा व्याकरणम् अनन्तरं चिन्तयामः किमर्थं तत्र एवम् अस्ति इत्यादि अधुना यत् आगच्छति तद् वदामः अस्तु वा पुनः तत् वाहनं तानि वाहनानि तत् पुष्पं तानि पुष्पाणि तत् फलं तानि फलानि उत्तमं तत् पुस्तकं तानि पुस्तकानि तत् कन्दुकं तानि कन्दुकानि उत्तमम् एषः बालकः आत्रेयः अत्र अस्ति आत्रेयः तत्रापि अस्ति अत्रापि अस्ति अस्तु आत्रेय बालकः एषः बालकः अमूल्यः अत्रापि अस्ति अमूल्यः बालकः राघवेन्द्रः अत्र अस्ति राघवेन्द्रः बालकः एषः बालकः एषः बालकः एषः बालकः एते बालकाः सः बालकः ते बालकाः एषः बालकः एते बालकाः एषः शिक्षकः एषः छात्रः छात्राः एषः सैनिकः एते सैनिकाः एषः सचिवः ग्रामः एषः देशः एषः वृक्षः
एते वृक्षाः एते वृक्षाः एषः दन्तः एते एते दन्ताः दन्ताः एते दन्ताः दन्तः दन्ताः एषः नास्ति एषः केशः एते केशाः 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 केशः केशाः केशः एते एषा बालिका एताः बालिकाः एषा बालिका एताः बालिकाः एषा उत्पीठिका वार्तापत्रिका एषा पाञ्चालिका एताः पाञ्चालिकाः तथैव एषा लेखनी एताः लेखन्यः एताः लेखन्यः एषा अङ्कनी एषः न एताः एषा मार्जनी मार्जन्यः एषा सम्मार्जनी सम्मार्जन्यः एषा घटी घट्यः एषा दूरवाणी अङ्कनी तथैव तत् पुस्तकं तानि पुस्तकानि एतत् पुस्तकं एतानि पुस्तकानि एतत् पुष्पं एतानि पुष्पाणि एतत् फलं एतानि फलानि एतत् कन्दुकं एतानि कन्दुकानि एतत् नगरं एतानि नगराणि मन्दिरं एतानि मन्दिराणि एतत् भवनं एतानि भवनानि एतत् गृहं एतानि गृहाणि एतत् उपनेत्रम् एतानि उपनेत्राणि अस्तु वा सः ते सा ताः तत् तानि एषः एते एषा एताः एताः एतत् एतानि अमूल्य महोदय भवान् पुरुषः उमेश भवान् पुरुषः कौस्तुभ भवान् पुरुषः राघवेन्द्र भवान् पुरुषः जय गणेश भवान् पुरुषः भवान् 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 भवन्तः भवन्तः पुरुषाः भवन्तः पुरुषाः राघव भवान् छात्रः राजेन्द्र भवान् छात्रः श्रीकान्त भवान् छात्रः राम भवान् छात्रः बालाजी भवान् छात्रः भवन्तः छात्राः भवन्तः छात्राः भवन्तः छात्राः श्याम श्याम भवान् पंडितः भवान् पंडितः आशीष भवान् पंडितः उमेश भवान् पंडितः भवन्तः पंडितः तत्र नवनीत भवान् पंडितः शिव भवान् पंडितः भवन्तः पंडिताः भवन्तः पंडिताः पंडितः पंडिताः भवान् भवन्तः किरण भवती बालिका हरिप्रिया भवती बालिका देविका बालिका नास्ति केवलम् उदाहरणं देविका भवती बालिका ऋचा भवती बालिका मैत्रेयी भवती बालिका भवत्यः भवती भवत्यः यथा लेखनी लेखन्यः अङ्कनी अङ्कन्यः भवती भवत्यः भवत्यः बालिकाः बालिकाः वीणा भवती सचिवा प्रिया भवती सचिवा शुभश्री भवती किम् उक्तवान् सचिवा सचिवा अस्तु नन्दिता भवती सचिवा कल्पना भवती सचिवा भवत्यः
सचिवाः भवत्यः सचिवाः भवती भवत्यः भवती भवत्यः अस्तु वा भवती भवत्यः भवान् भवन्तः भवान् भवन्तः अहम् अहं भारतीयः अहं भारतीयः वयं भारतीयाः वयं भारतीयाः अहं संस्कृतछात्रः वयं संस्कृतछात्राः वयं संस्कृतछात्राः अहं क्षम्यताम् अहं वयं अहं वयम् अहं छात्रः वयं छात्राः अहं शिक्षकः वयं शिक्षकाः अहं पण्डितः शिक्षकाः वयं पण्डिताः अहं मूर्खः वयं मूर्खाः अस्तु वा अहं वयम् अहं भारतीयः वयं भारतीयाः अहं वैद्यः वयं वैद्याः अहं सैनिकः वयं सैनिकाः अस्तु वा अहं वयम् अहं सः बालकः बालकः पठति बालकाः पठन्ति बालकाः पठन्ति पठन्ति पठति पठन्ति अस्माकं 12 पेज् हैण्डौट् अस्ति किल तत्र अस्ति पठति पठतु इन् बिट्वीन् you see white space you are not using दूरदृष्टि दिव्यदृष्टि आवश्यकम् अस्तु वा तत्र पठति पठन्ति बालकः पठति पठन्ति बालकः क्रीडति बालकाः क्रीडन्ति बालकः भवति भवन्ति बालकाः भवन्ति उत्तमं बालकः लिखति लिखन्ति बालकाः लिखन्ति बालकाः लिखन्ति अस्तु कः लिखति बालकः लिखति कः लिखति बालकः लिखति कः लिखति बालकः लिखति के लिखन्ति बालकाः लिखन्ति कः के का लिखति बालिका लिखति काः लिखन्ति बालिकाः लिखन्ति किं गच्छति वाहनं गच्छति कानि गच्छन्ति वाहनानि गच्छन्ति पुष्पं विकसति पुष्पं विकसति पुष्पं विकसति किं विकसति पुष्पं विकसति कानि विकसन्ति पुष्पाणि विकसन्ति पुष्पाणि विकसन्ति अस्तु वा तथैव अहं गच्छामि वयं गच्छामः पठामि पठामः गच्छामि क्रीडामि लिखामि लिखामः पठामि पठामः खादामि पिबामि उपविशामि उपविशामः उत्तिष्ठामि पश्यामि पश्यामः हसामि अस्तु वा अस्मिन् सप्ताहे एतस्य अभ्यासः एकवचनं बहुवचनं भिन्नप्रकारेण इत्युक्ते उदाहरणं प्रथमं तु तत्र बालकः एकवचने उदाहरणं पठति अस्ति किल क्रियापदकोष्ठकमस्ति तत्र किं कुर्मः पुनः यथा गतसप्ताहे आसीत् तथैव कालं 1 पठति क्रीडति तथा
अनन्तरं सः सा तत् एषः एषा एतत् भवान् भवती अनन्तरं रामः मास्तु रामः मास्तु सीता मास्तु जानकी मास्तु वाहनमपि मास्तु तत् केवलं सः सा तत् ते ताः तानि एषः एषा एतत् एते एताः एतानि भवान् भवन्तः भवती भवत्यः तत्र 8 times 2 एकवचने बहुवचने तत्र किं कुर्मः तत्र पठति क्रीडति अस्ति किल उदाहरणम् एकवचने वाक्यं सः पठति बहुवचने पठन्ति ते पठन्ति सा पठति ताः पठन्ति तत् पठति चिन्ता मास्तु तानि पठन्ति एषः पठति एते पठन्ति एषा पठति एताः पठन्ति एतत् पठति एतानि पठन्ति भवान् पठति पठन्ति पठन्ति बहुवचनं भवन्तः पठन्ति अस्तु वा भवती पठति भवत्यः पठन्ति अस्तु वा तथा अवगतं तत्र 8 पदानि सन्ति 8 पदानि एषः क्षम्यतां सः सा तत् एषः एषा एतत् त्रीणि 6 अनन्तरं भवान् भवति +2 8 तत्र बहुवचनरूपाणि तत्र भवन्ति परन्तु तत्र किमस्ति 8 पदानि क्रियापदकोष्ठकं तत्र वयं पदद्वयस्य वाक्यं कुर्मः तस्य एकवचने भवति तस्यैव वाक्यस्य बहुवचने परिवर्तनम् अस्तु वा सः पठति ते पठन्ति भवान् पठति भवन्तः पठन्ति तथा अस्तु वा तो तेन किं जातं 36 times 8 what is 36 times 8 quickly 288 times 2 576 288 एकवचने वाक्यानि 288 बहुवचने वाक्यानि अस्तु वा तदु तत्र पठति पठन्ति अनन्तरं तानि एव क्रियापदानि इदानीं किं कुर्मः अहम् इति एकमेव पदम् अहं पठामि वयं पठामः तत्र तु 36 times 2 तावदेव 72 अवगतं सो 288 + 36 एकवचने 288 + 36 बहुवचने अवगतम् एवं कुर्वन्ति चेत् शीघ्रम् आगच्छति अस्तु वा अस्तु आम् अस्तु अनन्तरं येषां कृते कदाचित् तत्र केचन छात्राः भवन्ति ते पृच्छन्ति बोनस् क्वेश्चन् अस्ति वा इति बोनस् होम्वर्क् किम् इत्युक्ते कः पठति इति प्रश्नः बालकः पठति के पठन्ति बालकाः पठन्ति का पठति बालिका पठति काः पठन्ति बालिकाः पठन्ति किं पठति तत् पठति चिन्ता मास्तु तत् पठति अथवा मित्रं पठति मित्रं पठति कानि पठन्ति मित्राणि पठन्ति अवगतं सो तद् बोनस् तत्र कः का किं के काः कानि इति बहुवचने अनन्तरं तत्र उत्तररूपेण कः बालकः का बालिका किं मित्रम् अस्तु वा you don't have to do anything else only 3 questions 3 answers परन्तु एकवचने बहुवचने अस्तु वा तदपि you don't have to do for all 36 verbs केवलं 5 वा 10 क्रियापदानि तद् बोनस् क्वेश्चन् इति चिन्तयतु अस्तु अत्र वयं एकं सुभाषितं वदामि सुभाषं श्रुत्वा वयं गच्छामः पूर्वम् उद्यमेन सिद्ध्यन्ति अभवत् किल तद् सः श्लोकः अभवत् किल अत्र उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः अभवत् वा
सः तत् सुभाषितम् अभवत्। अस्तु, तर्हि भिन्नं सुभाषितं। सुभाषित एवं भवति, पुस्तकमस्ति, पुस्तकमस्ति, पुस्तके अस्ति, सर्वमस्ति अत्र। एषः सः एकवचनं बहुवचनं, गच्छति गच्छन्ति, पठति पठन्ति, सर्वम् अत्र अस्ति, पुस्तके अस्ति, अत्र नास्ति। पुस्तके अस्ति, अत्र नास्ति। परीक्षा समयः, उदाहरणम् आत्रेय, परीक्षा समयः, मे मासे परीक्षा किल आत्रेयस्य, मे मासे वा जून् मासे वा, कदा परीक्षा, फाइनल एग्जाम्स कदा भवति? मे मासे भवति। यदा आत्रेय चिन्तयति, ओह फिजिक्स बुक अस्ति, फिजिक्स बुक मध्ये सर्वम् अस्ति, केमिस्ट्री बुक सर्वम् अस्ति, परन्तु यदा परीक्षां गच्छति सः लेखितुम्, अत्र नास्ति, किं करोति? उपयोगः नास्ति। पुस्तके अस्ति, परन्तु परीक्षा समये तस्य पुस्तके यदस्ति तस्य उपयोगः न भवति, अत्र अस्ति, उपयोगः भवति। पुस्तकस्था तु या विद्या, तथैव धनं, मम धनम्, उदाहरणं मम धनम् अस्ति, अमूल्यमहोदयस्य कृते अहं ददामि इति चिन्तयामि, एवमेव उदाहरणं। मम धनं कुत्र? अत्र नास्ति, कुत्र अस्ति? अमूल्यमहोदय अस्ति किल, तस्य समीपे मम धनम् अस्ति। अहम् ऐफोन् आपणं गच्छामि, ऐफोन् शाप्, तत्र किमपि क्रेतुम् इच्छामि, मे बि न्यू गैजेट् किम्। सः आपणिकः पृच्छति, धनं, धनं कुत्र अस्ति? अत्र नास्ति, कुत्र अस्ति? अमूल्यमहोदयस्य समीपे अस्ति। अहं तु अत्र कैलिफोर्निया मध्ये अस्मि, महोदयः सिन्सिनाटि मध्ये अस्ति। ऐफोन् जनः ददाति वा? गैजेट् न ददाति, धनं ददातु इति वदति। परहस्तगतं धनम्, अन्यस्य कृते वयं धनं दद्मः, तद् परहस्तगतं धनं। कार्यकाले समुत्पन्ने, यदा समयः आगच्छति तदा पुस्तकस्था तु या विद्या पुस्तके अस्ति, यत् धनम् अन्यस्य कृते वयं दत्तवन्तः तद् धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनं, तस्याः विद्यायाः उपयोगः न भवति, तस्य धनस्य परहस्तगतं धनं यदस्ति तस्य धनस्य उपयोगः अपि न भवति इति सुभाषितम्। अहं सुभाषितं द्विवारं वदामि, प्रथमवारं शृण्वन्तु, द्वितीयवारं मया सह अनुवदन्तु, अस्तु वा? कृपया म्यूट् कुर्वन्तु सर्वे। म्यूट् कृतवन्तः वा? सर्वे म्यूट् कुर्वन्तु कृपया। पुस्तकस्था तु या विद्या, पुस्तकस्था तु या विद्या, परहस्तगतं धनं, परहस्तगतं धनं, कार्यकाले समुत्पन्ने, कार्यकाले समुत्पन्ने, न सा विद्या न तद्धनं, न सा विद्या न तद्धनं। तदर्थमेव वयं किं कुर्मः? आत्रेय पठतु सम्यक्, ज्ञानम् अत्र, ज्ञानम् अस्ति परन्तु अत्र मास्तु, अत्र भवतु। तथैव धनं, केवलं तद् उदाहरणरूपेण उक्तमस्ति, सत्यं धनं सर्वदा अत्रैव न मा भवतु, दानमपि कुर्मः। तन्निमित्तमपि अन्यत् एकं सुभाषितमस्ति धनविषये, अनन्तरं वयं तत् पठामः। अस्तु, एतत् सुभाषितमपि अहं पुनः प्रेषयामि, भवन्तः सुभाषितमपि कुर्वन्तु। To all of you, the subhashitani are really good. They are very, principles are explained very simply in very few lines. Particularly, udaharanam Haripriya Bhagini Bhavati Atrayam tad pathayatu. Itukte kanthasti karotu saha. Vayamapi, anyapi kanthasti kurmaha. Sometimes we think, oh, we are very old, we cannot memorize ityadikam. Parantu, trying to memorize itself is a good exercise for all of us. It will help us here. Tadarthameva kanthasti kurmaha vayam. Astu, atta mangalashokamukto samapayamaha. Sarve bhavantu sukhinah, sarve santu niramayaha,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। यथा पूर्वमहं वदामि स्म तत् अमूल्यमहोदयं श्वः श्वः चैत्रपूर्णिमा अस्ति। संस्कृतभारत्या एकं चलचित्रं निर्मितमस्ति। सो वी हैव मेड ए मूवी बेस्ड ऑन श्री सत्यनारायण कथा, a Sanskritam animated movie based on Satyanarayana Katha, and that movie will be released tomorrow. Of course, it is an in-person program, so those people, I don't know how many of you are near Aldi, Virginia. This is near the IAD airport, about 25 minutes from there. And if you have friends or family nearby that area, please let them know. They can go and see that in person. In the evening, 5 to 8. तत् आरम्भे सत्यनारायण पूजा भवति, अनन्तरं लोकार्पण कार्यक्रमः, where the movie will be shown. It's about 40-minute long movie, exactly as the story goes, right? In Satyanarayana Katha, we must have heard in our, whenever we did puja, for example, or maybe in temple, a friend's home, or our own home. Tad animated movie rupena tad kritamasti. So anantaram bhavantah api, if you want to have a private showing, it is actually free. But only thing is you need to let us know, and we will give you a. It is on an OTT platform. We'll give you the login information, and at particular time, whenever you want to have a showing, let's say, a few families have gathered, for example, that you need to. But since it's a puja related movie, you need to kind of observe certain things when you watch the movie. It's not like any other regular entertainment movie, right? So it's only 40 minutes, and it will be really good for children to watch it and other things, particularly. So tat kartum shaknum. Because many of our families in America, when we do Satyanarayana Puja, we read the story in English, actually, not in many times, not in our own language many times. So, but this is in Sanskritam, and also simple Sanskritam, anybody can follow. Plus, it's a movie, right? So we can see the action also at the same time. Astu. Sarve bhavanta sukhinah abhavat va athva na uktvan va? Bhavat va? Abhavat. Tarhi atra विरमामः. प्रश्नाः सन्ति चेत् पृच्छन्तु।